एकः प्रश्नः अस्ति। केचन जनाः वदन्ति, कः अपि विजयी भवतु, कथं नु अस्माकं जीवनं परिवर्तते। तर्हि वयं किमर्थं मतदानं कुर्मः? साधु प्रश्नः। यन् प्रतिनिधिं वयं निर्वाचयामः ते एव जलव्यवस्थानिर्माणम्, आरोग्यव्यवस्थानिर्माणं, मार्गनिर्माणं, महाविद्यालयनिर्माणं, नौकरव्यवस्थानिर्माणं च निर्धारयन्ति। अतः मतदानं केवलं कर्तव्यं न, किन्तु भवितव्यनिर्णयः अपि अस्ति। अहो, सर्वे वदन्ति मतं दातव्यं, किन्तु मम एकं मतं किमर्थं प्रभावः करिष्यति? अहं मतदानं न करोमि, गृहे एव स्थितवान् श्रेयः। भवतः वचनं न युक्तम्। एकस्यापि मतस्य महती शक्तिः अस्ति। यदि भवन्तः मतदानं न कुर्वन्ति तर्हि समाजे अपि प्रभावः दृश्यते। देशे अपि भवतः मतम् अपेक्षते। शृणुत, मतदानं केवलम् अधिकारः न, अपि तु धर्मः अपि। यः न मतदानं करोति सः स्वयं भविष्यं नाशयति। मतदानस्य कृते एव योग्यः प्रतिनिधिः निर्वाच्यते। अहं तु अत्यन्त उत्साहित अस्मि। अद्य प्रथमवारं मतदानं करिष्यामि। मम मतमेव मम शक्तिः। देशपरिवर्तनाय एकमतम् अपि पर्याप्तम्। नागरिकस्य बलं तस्य मतमेव। मतदानेन राष्ट्रं दृढं भवति। अतः सर्वेः मतं दातव्यम् इति नूनम्। यदि वयं मतदानं कुर्मः तर्हि उत्तमशासनं लाभं। मतदानं विरमणं राष्ट्रस्य अवनतिः। अतः सर्वे नागरिकाः सज्जताः स्वीयं मतं दद्यात्। यूयं सर्वे सम्यक् उक्तवन्तः। क्षम्यताम्, अहं प्रमादं कृतवान्। अद्य अहं निश्चितं मतदानं करिष्यामि। मम मतस्य अपि मूल्यम् अस्ति। अत्र सर्वपङ्क्त्या स्थाप्यन्ताम्। मतदानप्रक्रिया सरलं सुरक्षितं गोपनीयं च अस्ति। कृपया स्वपरिचयपत्रं दर्शयन्तु। आगच्छामि, मतदानं कुर्मः, लोकतन्त्रं गृह्यं, देशं प्रगत्यै नेतुं सङ्कल्पयामि। अस्माकं सन्देशः सुलभः। प्रत्येक नागरिक सजग व्हावे, मतदानं कुर्यात्, लोकतंत्रं दृढीकुर्यात्। धन्यवादः।